श्रीगुरुभ्यो नमः अखण्डमण्डलाकारम् व्याप्तं येन चराचरम् तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः उत्तमेषु उत्तमाः अस्माकं गुरवः प्राप्तं चेत् गुरोः अस्माकं जीवनं सर्वं मधुरजलस्य अदभित्तं आद्रश गुरुः हो मूल्यं अज्ञातानां जीवनं दीप्ततापसः अग्निशकटी सदविद्या सदबुद्धिं दत्वा मनसः अंगणे कुर्वन्ति ज्ञानस्य लाङ्गलं अनवरतम् इत्यमेव भवतु अस्माकं जीवने तेषां कारुण्यम् अस्माकं प्रतिवन्दनायाम् पूरितः भवतु लवः धन्यवादः